सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भक्तसेवा। आसीत् कश्चन नापितः। सः प्रतिदिनं राजप्रासादं गत्वा राज्ञः मुखक्षौरं करोति स्म। सः महादैवभक्तः अपि आसीत्। प्रतिदिनं प्रातः सः भगवतः ध्यानं नियततया कृत्वा एव कार्ये प्रवर्तते स्म। ध्यानं विना तस्य कार्यारम्भः न भवति स्म एव। अथ एकदा सः भगवन्तं पूजयित्वा ध्यानमग्नः अभवत्। ध्यानमग्नेन तेन समयातिक्रमः न ज्ञातः एव। समये तस्य अनुपस्थितिं दृष्ट्वा राजा नितरां कुपितः। सः सेवकान् प्रेषितवान्। तम् अचिरात् एव आनयन्तु इति आदिश्य। यदा भटैः नापितस्य गृहं गतं तदा तान् दृष्ट्वा नापितस्य पत्नी नितरां भीता। सा झटिति देवगृहं गतवती भटानाम् आगमनं निवेदयितुम्। तदा पतिः ध्यानमग्नः दृष्टः तया। तस्य ध्यानस्य भङ्गं कर्तुम् अनिच्छन्ती सा बहिः आगत्य भटान् अवदत्। आर्यपुत्रः गृहे नास्ति, बहिः कुत्रापि गतः। सः यदा गृहं प्रत्यागमिष्यति तदा अहं झटिति एव तं प्रेषयिष्यामि इति। ते भटाः वस्तुतः नापितस्य विषये असूयावन्तः आसन्। अतः ते प्रासादम् आगत्य राजानम् अवदन्। सः नापितः गृहे एव आसीत्, तथापि तस्य भार्या अनृतम् अवदत् सः गृहे नास्ति इति। एतत् श्रुत्वा नितरां क्रुद्धः राजा पुनः भटान् प्रेषितवान्। तं पाशैः बद्ध्वा जले क्षिपन्तु इति आदिश्य। ते भटाः आनन्देन नृत्यन्तः पुनः नापितस्य गृहं प्रति प्रस्थिताः। तावता परमेश्वरः भक्तसंरक्षणार्थाय नापितः इव एव वेषभूषादिकं धृत्वा राजद्वारम् आगतः। तस्य दर्शनात् राज्ञः कोपः झटिति उपशान्तः। सः तं किमपि न अवदत् एव। नापितवेषधारी भगवान् राज्ञः क्षौरम् अकरोत्। तस्य हस्तकौशलं दृष्ट्वा राजा नितरां प्रसन्नः मुग्धः च अभवत्। सः सुगन्धतैलम् आनाय्य तेन शरीरमर्दनम् अकारयत्। तदवसरे तस्य चतुर्भुजरूपं तैलपात्रे तेन दृष्टम्। राजा मुखम् उन्नीय अपश्यत्। तत्र द्विहस्तः एव दृश्यते। तदीयं द्विधा रूपं दृष्ट्वा अतीव विस्मितः मोहितः च राजा तस्मै बह्वीः सुवर्णमुद्राः अयच्छत्। ताः गृहीत्वा बहिः आगत्य भगवान् अदृश्यतां गतः। गृहम् आगतान् भटान् दृष्ट्वा स्वस्य विलम्बं स्मरन् खेदं च अनुभवन् नापितः तैः सह वेगेन गृहात् निर्गतवान्। प्रासादम् आगत्य राजानं नमस्कुर्वन् क्षमां याचन् सः अवदत्, महाराज, क्षन्तव्यहम्। अज्ञानवशात् मया विलम्बः कृतः। मम एषः अपराधः क्षन्तव्यः इति। तदा राजा अवदत्, इदानीमेव मुखक्षौरं कृत्वा गतवान् भवान् पुनः किमर्थम् आगत्य क्षमां प्रार्थयति? तदस्तु, भवान् स्वस्य चतुर्भुजरूपं पुनरेकवारं प्रदर्शयतु इति। तस्य वचनस्य श्रवणेन नापितः अवगतवान् यत् स्वयं भगवानेव आगत्य राज्ञः मुखक्षौरादिकं कृतवान् अस्ति इति। सः विलपन्, हे भगवन्, मम रक्षणार्थं भवान् कीदृशं नीचकर्म कृतवान्? राज्ञः मुखक्षौर शरीरमर्दनादिकं कृतवान्। राज्ञे दर्शनं दत्तवान्। मया किम् अपराधम्? यदि दर्शनं न दास्यति तर्हि अहं प्राणान् त्यक्ष्यामि इति। सन्तुष्टः भगवान् पुनः प्रत्यक्षः अभवत् तयोः पुरतः।